ॐ गणपतये नमः श्रीगुरुभ्यो नमः अथ श्रीमार्तण्डभैरवस्वामी अष्टोत्तरशतनामावलिः ॐ उग्राय नमः ॐ प्रसन्नाय नमः ॐ भगवते नमः ॐ देवराजे नमः ॐ खड्गधारिणे नमः ॐ रजनीचूर्णधारिणे नमः ఓం ప్రసన్నాత్మనే నమ ఓం ఢమరువరధారిణే నమ గ్రోధాగ్నే నమ సౌమ్యవదనాయ నమ ఓం చంద్రరేఖా విభూషణాయ నమ మల్లాంతకాయ నమకాళకాయ నమ మణిసూదనాయ నమ సుందరాయ నమ త్రిశూలధారిణే నమ నాథాయ నమ ॐ अनाथाय नमः ॐ नाथसुभ्रभाय नमः ॐ करुणापूर्णरूपाय नमः ॐ क्रोधरूपाय नमः ॐ सुमङ्गलाय नमः ॐ हिमकलशाय नमः ॐ श्रेष्ठाय नमः ॐ वरिष्ठाय नमः ॐ महाबलाय नमः ॐ महापाणये नमः ॐ महामूर्धे नमः ॐ महावाजिसुवाहनाय नमः ॐ महादीर्घाय नमः ॐ महाह्रस्वाय नमः ॐ महासौम्याय नमः ॐ महाक्रूराय नमः ॐ महादेवाय नमः ॐ महाखड्गाय नमः ॐ महाशूराय नमः ॐ महाप्रभवे नमः ॐ अतितीक्ष्णाय नमः ॐ ज्वलाय नमः ॐ भक्तोच्चितदात्रे नमः ॐ भक्तप्रियाय नमः ॐ रौद्राय नमः ॐ शर्वाय नमः ॐ सर्वसाक्षिणे नमः ॐ मालसावल्लभाय नमः ॐ राज्ञे सदापानपात्रधृते नमः ॐ भवज्ञाय नमः ॐ भवहर्त्रे नमः ॐ संसारपालकाय नमः ॐ महते नमः ॐ विभवे नमः ఓం స్థాన ం స్థానస్థానస్థి నమ పూజ్యాయ నమ మహాధిపాయ నమ మహతో మహీయసే నమ ఋండమానాధృతే నమ వకస్థల విశాలినే నమ ఓ క్రోధమూర్త నమ ఓం మహామూర్త నమ ఓం ప్రసన్నవదనాయ నమ ఓం విభవాయ నమ నావర్ణాయ నమ ॐ अप्रसव्याय नमः ॐ स्तव्याय नमः ॐ परमात्मने नमः ॐ व्यापकाय नमः ॐ सर्वभूतेशाय नमः ॐ दात्रे नमः ॐ क्रूराय नमः ॐ प्रभवे नमः ॐ ऊमिघ्नाय नमः ॐ शार्दूलाजिनदिव्याम्बरधराय नमः ॐ मालसाप्राणरूपाय नमः ॐ दैत्यान्तकाय नमः ॐ स्थाणवे नमः ॐ अर्यम्णे नमः ॐ महाभूतात्मने नमः ॐ पञ्चभूतात्मने नमः ॐ सुराधिपाय नमः ॐ खड्गराजाय नमः ॐ महाराजाय नमः ॐ महीराजाय नमः ॐ महातपसे नमः ॐ शुभाय नमः ॐ शुभरूपाय नमः ॐ बहुरूपाय नमः ॐ शूलिने नमः ॐ कल्याणदाय नमः ॐ कञ्जपात्राक्षाय नमः ॐ पावनाय नमः ॐ कलिदोषहर्त्रे नमः ॐ कृपालवे नमः ॐ सत्कृपाधीशाय नमः ॐ कमलापतये नमः ॐ श्रीगर्भाय नमः ం భవాయ నమ భానవే నమ శర్వాయ నమ సర్వసాక్షిణే నమ ఓం అవ్యక్త ఓం వ్యక్తూపాయ నమ నిర్గుణాయ నమ ఓం గుణాత్మనే నమ ఓం నిర్జరాయ నమ ఓ జన్మరహిత ఆత్మ నమ పర నమ ॐ श्रीमन्मांसामार्तण्डभैरवाय नमः इति श्रीमार्ताण्डभैरव अष्टोत्तरशतनामावलिः सम्पूर्णा जय मल्लारि जय मल्लारि जय जय मल्लारी